श्री सूर्य दिव्य कवच स्तोत्र विनियोगः। ॐ अस्य श्री सूर्य नारायण दिव्य कवच स्तोत्र महामन्त्रस्य हिरण्यगर्भर्षिः अनुष्टुप् छन्दः श्री सूर्य नारायणो देवता सों बीजं ह्रियां शक्तिः यां कीलकं श्री सूर्य नारायण प्रसाद सिद्ध्यर्थे जपे विनियोगः करन्यासः। ॐ श्री सूर्यनारायणाय अङ्गुष्ठाभ्यां नमः। पद्मिनी वल्लभाय तर्जनीभ्यां नमः। दिवाकराय मध्यमाभ्यां नमः। भास्कराय अनामिकाभ्यां नमः। मार्ताण्डाय कनिष्ठिकाभ्यां नमः। आदित्याय करतलकरपृष्ठाभ्यां नमः। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्मसाक्षी परं तपः। आदित्यकवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु। कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्य प्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्य प्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान। त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुर्मे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परम तपः। आदित्य कवचम पुण्य यः पठेत् सततं शुचिः सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत् शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जंघे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वांगं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत् शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत् नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः पातु मे हृदयं पूषा वक्षः पातु तमोहरः कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः जंघे पातु सहस्रांशुः पादौ सर्वसुरार्चितः सर्वांगं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः सहस्रभानुरमे विद्यां। पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। क्षयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। क्षयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रव वर्जितः। तापत्रय विहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्ण तनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्म व्याधि विवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरंजीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो। बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वाङ्गं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोगविनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसादसिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम्। अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति। ध्यान त्रिमूर्तिरूपं विश्वेशं शूलमुदगरधारिणं हिरण्यवर्णं सुमुखं छायायुक्तं रविं भजे। भास्करो मे शिरः पातु ललाटं लोकबान्धवः। कपोलौ त्रयीमयः पातु नासिकां विश्वरूपभृत्। नेत्रे चाधोक्षजः पातु कण्ठं सप्ताश्ववाहनः। मार्ताण्डो मे भुजौ पातु कक्षौ पातु दिवाकरः। पातु मे हृदयं पूषा वक्षः पातु तमोहरः। कुक्षिं मे पातु मिहिरो नाभिं वेदान्तगोचरः। द्युमणिर्मे कटिं पातु गुह्यं मे अब्जबान्धवः। पातु मे जानुनी सूर्यो ऊरू पातुर्विक्रमः। चित्रभानुः सदा पातु जानुनी पद्मिनी प्रियः। जङ्घे पातु सहस्रांशुः पादौ सर्वसुरार्चितः। सर्वांगं पातु लोकेशो बुद्धिसिद्धिगुणप्रदः। सहस्रभानुरमे विद्यां पातु तेजः प्रभाकरः। अहोरात्रौ सदा पातु कर्म साक्षी परं तपः। आदित्य कवचं पुण्यं यः पठेत् सततं शुचिः। सर्वरोग विनिर्मुक्तो सर्वोपद्रववर्जितः। तापत्रयविहीनः सन् सर्वसिद्धिमवाप्नुयात्। संवत्सरेण कालेन सुवर्णतनुतां व्रजेत्। शयापस्माग्रकुष्ठादि गुल्मव्याधिविवर्जितः। सूर्यप्रसाद सिद्धात्मा सर्वाभीष्टफलं लभेत्। आदित्यवासरे स्नात्वा कृत्वा पायसमुत्तमम् अर्कपत्रे तु निक्षिप्य दानं कुर्याद्विचक्षणः। एव भुक्तं व्रतं सम्यक् संवत्सरमथाचरेत्। पुत्रपौत्रान् लभेल्लोके चिरञ्जीवी भविष्यति।